स्टार्ट कर ले भाई, पहले अपना कैमरा। ठीक है। ओम गंगणपतये नमः। एकदंताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं तरञ्जवरदं हस्तैर्विभ्राणं घोषकत्रयं रक्तं लम्बोदरं शोर्पकर्णकं रक्तवाससं रक्तगन्धानलिप्ताङ्गं रक्तपुष्पैः सुपूजितम् हस्तादसंपिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं जायते यो नित्यं प्रयोगी नमो प्रातपतये नमो गणपतये नमः कमलपतये नमः नमो विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमः। एतदसर्ववीरशय्योधीते तत्ब्रह्मभूयाय कल्पते सर्वविघ्नैर्नमास्यते सर्वतः सपञ्चमहापापात् प्रमुच्यते। आजमधीयानो दिवसकृतं पापं नाशयति, प्रातरधीयानो रात्रिकृतं पापं नाशयति। सायं प्रातः प्रयुञ्जानः पापो पापो भवति, सर्वत्राधीयानो विघ्नो भवति, धर्मार्थकाममोक्षं च विन्दति। इदमसर्वशीर्षमशिष्याय न देशं यो यदि मोहात् सपापीयान् भवति। सहस्रावर्तनाद्ययं काममधीते सन्तमनेन साधयेन अनेन गणपतिमभिषिञ्चति पराग्नि भवति, शतभ्यामनष्टं भवति, समिद्यावान् भवति। नित्यसर्वणवाक्यं ब्रह्माद्यावरणं विद्यान्वविभेति कदाचरेति यो दूर्वाङ्कुरैर्यजति स वै श्रवणोपमो भवति, यो राजैर्यजति स यशोवान् भवति, स वेदावान् भवति। यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति। यस्साज्यसमिद्धिर्यजति स सर्वं लभते, स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यक् ग्राहयित्वा सूर्यवर्चस्वी भवति। सूर्यग्रहे महानस्यां प्रतिमासन्निधौ वायत्वा सिद्धमन्त्रो भवति। महाविघ्नात् प्रमुच्यते, महादोषात् प्रमुच्यते, महापापात् प्रमुच्यते। स सर्वविद् भवति, स सर्वविद् भवति। य एवं वेद नित्यपरिषत् शृणुयामदेवा सत्यं पश्येमाक्षरैरङ्गैः स्वस्ति न इन्द्रो वृद्धश्रवाः, स्वस्ति नः पूषाश्रवेणाः, स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः, स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः। श्रीमहागणपत्यर्पणमस्तु। ॐ श्रीमहागणपतये नमः। आदित्य हृदयम् ततो युद्ध परिश्रान्तं समरे चिन्त। ये सीढ़ी नहीं है, सिर्फ वहाँ पर सीढ़ी है ध्यान से, उसके बाद ध्यान से। ततो युद्ध परिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितम्। दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम्। उपागम्याब्रवीत् रामम् अगस्त्यो भगवान् ऋषिः। राम राम महाबाहो शृणु गुह्यं सनातनम्। येन सर्वा नरीन् वत्स समरे विजयिष्यसि। आदित्य हृदयं पुण्यं सर्वशत्रुविनाशनम्। जयावहं जपेन्नित्यं अक्षय्यं परमं शिवम्। होगी। सर्व। आपको पूरी।